नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय
यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति
तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा।
नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय
यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति
तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा।
ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भवमि यश्च मम सुखं पश्यति तं तं मोहयतु स्वाहा।